अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिश्रवाः। अमृतः शाश्वतस्तानुः वरारोहो महातपाः। सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः। चतुरात्मा चतुर्व्यूहा चतुरष्टचतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनि पुनर्वसुः। उपेन्द्रो वामनः प्रांशु अमोघः शुचिरुचितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देशवपुः श्रीमान् अमेयात्मा महाधृदृक्।